পারলাম। পয়ঃ পৃথিব্যাং পয়ো খাদেষু পয়ো দিব্যন্তরিক্ষে পয়োধাः পয়সতে প্রদিশः সন্তমসিম বিষ্ণোররাতমসি বিষ্ণো সর্বত্রেষ্ঠ বিষ্ণো সুরসি বিষ্ণো দ্রবোসি বিষ্ণবসি বিষ্ণবেতা দেবতা বাতো দেবতা সূর্যো দেবতা চন্দ্রমা দেবতা বসবো দেবতা রুদ্রা দেবতা দিত্যা দেবতা মরুতো দেবতা বিশুবা দেবতা বৃহস্পতির্দেবতেন্দ্রো দেবতা বরুণো দেবতা দ্যোः শান্তিরন্তরিক্ষগুं শান্তিः तापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वदेवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः। ॐ सिंहस्य कृतन्तस्य कविलोके गतकर्णकालं च विकटो विघ्नाशो विनायकातुम्रकेतुगुणादक्षो बालचन्द्रो गजाननो द्वादशेतानि नामानि पठे चन्द्यादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटस्यैव विघ्नतस्य न जायते अभिसिद्ध्यार्थ पूजितो यः सुरासुरे सर्वविघ्नहरतस्मै गणाधिपतये नमः। ॐ लक्ष्मीनारायणाभ्यां नमः, ॐ उमामहेश्वराभ्यां नमः, ॐ हिरण्यगर्भाभ्यां नमः, सिद्धपुरन्द्राभ्यां नमः, ॐ इष्टदेवताभ्यो नमः, ॐ कुलदेवताभ्यो नमः, ॐ ग्रामदेवताभ्यो नमः, ॐ सर्वेभ्यो देवेभ्यो नमः, ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः, ॐ श्री महाकाली महालक्ष्मी महासरस्वती देव्येभ्यो नमः। ॐ शान्ति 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 सुशान्तिर्भवतु। यः गच्छ यः तिष्ठत। जल एतान् पाद्यादीन् ईखोर्कः नमः श्री सूर्यादि देवताभ्यो नमः। देवताभ्यो नमः। इदमनुलेपनं नमः श्री सूर्यात् पञ्चदेवताभ्यो नमः। इदमनुलेपनं नमः श्री सूर्यात् पञ्चदेवताभ्यो नमः। अक्षरतिदमक्षतम् नमः श्री सूर्यादि पंचदेवताभ्यो नमः। इदमक्षतं नमः श्री सूर्यादि पंचदेवताभ्यो बिल्वातिदं बिल्वपत्रं नद्या नमः श्री सूर्यादि पंचदेवताभ्यो नमः। इदमाचमनीयं नमः श्री सूर्यादि पंचदेवताभ्यो नमः। फूले पुष्पाञ्जलिः नमः श्री सूर्यादि पंचदेवताभ्यो नमः। तीन नमः श्री भगवान् विष्णु यः गच्छ यः तिष्ठत। विष्णवे नमः। नमः भगवते श्री विष्णवे नमः। एते जगतिला नमः भगवते श्री विष्णवे कलशगणेशाय नमः। इदमक्षतं नमः श्री कलशगणेशाय नमः। इदमक्षतं बिल्वपत्रं नमः श्री कलशगणेशाय नमः। जल एतान् गन्धपुष्प धूपदीप ताम्बूल यथा वा नानाविध नैवेद्य नमः श्री कलशगणेशाय नमः। हस्ते स्फटिकमालिकां निदधतीं पद्मासने संस्थितां वन्दतां परमेश्वरीं भगवतीं बुद्धिं प्रदां शारदां। चल जाओ भगवती के। And yeah, Shivam. नवग्रह यः आगच्छे यः तिष्ठत जल एतान् पात्यादि। नमः श्री श्रीराजगुरुभ्यो नमः। लेपनं नमः श्री श्रीराजगुरुभ्यो नमः। अक्षातीदमक्षतं नमः इदमक्षतं नमः श्री सूर्यादिनवगुरुभ्यो नमः। नमः श्री सूर्यादिनवगुरुभ्यो नमः। फूलिदं पुष्पं नमः श्री सूर्यादिनवगुरुभ्यो नमः। इदं पुष्पं नमः श्री सूर्यादिनवगुरुभ्यो नमः। इदं पुष्पं नमः श्री सूर्यादिनवगुरुभ्यो नमः। द्विविधं गुरुवादिनं नमः श्री सूर्यादिनवगुरुभ्यो नमः। बिलपातिबिन्दुचक्रं